श्रीमते रामानुजाय नमः। श्री महालक्ष्म्यै नमः। श्री लक्ष्मी सहस्रनाम स्तोत्रम्। नाम्नां सहस्रं च ब्रूहि गार्ग्य महामते। महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्य सन्निभम् अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिक कर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्यमनु ब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः। आस्तिक्य सिद्धये नृणां क्षिप्रधर्मार्थ साधनम्। खिद्यन्ति मानवा सर्वे धनाभावेन केवलम्। सिद्ध्यन्ति धनिदोऽन्यस्य नैव धर्मार्थकामना। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता। केन वा ब्रह्म विद्यापि केन मृत्युविनाशिनी। सर्वा संसारभूतैका विद्यानां केन कीर्तिता। प्रत्यक्ष सिद्धिदा ब्रह्मन् तामाचक्ष्व दयानिधे। सनत्कुमार उवाच। साधु पृष्टं महाभागा सर्वलोकहितैषिणः। महतां एष धर्मश्च नान्येषामिति मे मतिः। ब्रह्म विष्णु महादेव महेन्द्रादि महात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मी नाम सहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः। किं पुनष्टज्जपाजापि सर्वेष्टार्थान् अवाप्नुयात्। अथ सङ्कल्पः। अस्य श्री लक्ष्मी दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य आनन्दकर्दम चिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः। अनुष्टुप् छन्दः। विष्णुमाया शक्तिः। महालक्ष्मी परा देवता। श्री महालक्ष्मी प्रसाद द्वारा सर्वेष्टार्थ सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। पद्मनाभ प्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्याये चन्द्रसहोदरी। इच्छारूपां भगवतः सच्चिदानन्दरूपिणी सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणी। अथ लक्ष्मी सहस्रनाम स्तोत्रम्। नित्या घटानन्त नित्या नन्दिनी जनरञ्जिनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी। महालक्ष्मी महाकाली महाकन्या सरस्वती भोगवैभव सन्दात्री भक्तानुग्रहकारिणी। ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्ति मातृका बीजरूपिणी। नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रि कालरात्रि त्रिलोचना। भद्रकाली कराली च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा। चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजयिनी देवी त्रैलोक्यविजयोत्तमा। सिद्धलक्ष्मी क्रियालक्ष्मी मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा। प्रत्यङ्गिरा धरा वेला लोकमाता हरिप्रिया पार्वती परमा देवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली मा पञ्चिका वाग्मी हवि प्रत्यधि देवता देवमाता सुरेशाना देवगर्भाम्बिका धृति सङ्ख्या जातिः क्रियाशक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यशङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूति सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीर निवासिनी जया च विजया चैव जयन्ती चापराजिता कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्तिः श्रीशक्तिर्ब्रह्म विष्णु शिवात्मिका इदा पिङ्गलिका मद्या मृणाली तन्तुरूपिणी यज्ञेशानी प्रता दीक्षा दक्षिणा सर्वमोहिनी अस्ताङ्गयोगिनी देवी निर्बीज ध्यानगोचरा सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रभा देवी सदङ्गादिपदक्रमा शिवादात्री शुभानन्दा यज्ञकर्मस्वरूपिणी व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी एकाक्षरपरा तारा भवबन्धविनाशिनी विश्वम्भराधराधारा निराधाराधिकस्वरा राकाकुहूरमावास्या पूर्णिमानुमती द्युती श्रीनीवाली शिवावस्या वैश्वदेवी पिसङ्गिला पिप्पला च विशालाक्षी रक्षोऽग्नि वृष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी शारदा सरसन्दाना सर्वशस्त्रस्वरूपिणी युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी गङ्गा सरस्वती वेणी यमुना नर्मदापगा समुद्रवसनावासा ब्रह्माण्डश्रोणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी कालिका चक्रिका देवी सत्या तु भतुका स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भराधरा कर्त्री गलार्गलविभञ्जनी सन्ध्या रात्रि दिवा ज्योत्स्ना कला कास्तानिमेषिका पूर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला कीलिका शोका मल्लिका नवमल्लिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका कौशिकी वैदिकी देवी शौरिरूपाधिकातिभा दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा श्रीसौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका श्रद्धा मेधा कृति प्रज्ञा धारणा कान्तिरेव च श्रुतिस्मृतिधृतिर्धन्या भूतिरिस्तिर्मनीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी महेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रयनिर्मुक्ता गुणत्रयविवर्जिता। ईशनत्रयनिर्मुक्ता सर्वरोगविवर्जिता योगिध्यानान्तगम्या च योगध्यानपरायणा त्रयीशिखा विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमलाभासा पद्मा पद्मवती कृती गौतमी गोमती गौरी ईशाना हंसवाहिनी नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा स्तम्भिनी सोमिनी मारी ब्राह्मिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादूता स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीता बिन्दुनादकलात्मिका दशवायुजयाकारा कला षोडश संयुता काश्यपी कमला देवी नादचक्रनिवासिनी मृदाधारा स्थिरा गुह्या देविका चक्ररूपिणी अविद्या सार्वरी भुञ्जा जम्भासुरनिबर्हिणी श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीवनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी कासिका क्षमा सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी सख्या साम्बरी चक्रधारिणी दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहती चिन्तामनिश्चिदानन्दा पञ्चबाणाग्रबोधिनी बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका सन्ध्या बलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा वासवी दारुणी सेना कुलिका मन्त्ररञ्जनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्त्रब्राह्मणविद्यार्था नादरूपा हविस्मती आतर्वणिः श्रुतिः शून्या कल्पना वर्जिता सती सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वभर्त्री क्षराक्षरा हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी कोकिला कुलचक्रेशा पक्षतिः पङ्क्तिपावनी सर्वसिद्धान्तमार्गस्था सद्वर्णावरवर्जिता सररुद्रहराहन्त्री सर्वसंहारकारिणी पुरुषा पौरुषी तुष्टी सर्वतन्त्रप्रसूतिका अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी भार्गवी भूजुषी विद्या सर्वोपनिषदा स्थिता व्योमकेशाखिल प्राणा पञ्चकोशविलक्षणा पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा जगज्जरा जनित्री च पञ्चकर्म प्रसूतिका वाग्देव्याभरणाकार सर्वकाम्यस्थिता स्थिति 18 चतुष्षष्टिपीतिका विद्यया युता कालिका कर्शन श्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोकवाराही धरिणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्वला स्थिरा लक्ष्मीर्जरा मरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देवमाता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्ट विभ्राजद्विकृताकृति। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्याति च भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्भरी महासोना गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक् सकारान्ता सर्वविद्यादिदेवता। मन्त्रव्याख्यान निपुणा ज्योतिः शास्त्रैकलोचना। इदा पिङ्गलिका मद्या सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैसारधिमतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहा श्रोणिवेला बहिर्बलिः। जम्मिनी जृम्भिणी जम्भ कारिणी गणकारिका। सरणी चक्रिकानन्ता सर्वव्याधि चिकित्सकी। देवकी देव संकासा वारिधी करुणाकरा। सर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थपरा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कला लोका ज्ञानकर्मादिका गुणा। सबन्ध्वानन्द सन्दोहा व्योमाकारा निरूपिता। गद्यपद्यात्मिका वाणी सर्वालङ्कार संयुता। साधुबन्ध पदन्यासा सर्वौको गतिकावलिः। सत्कर्मा कर्कसाकारा सर्वकर्म विवर्जिता। आदित्यवर्णा चापर्णा कामिनी वररूपिणी। ब्रह्माणि ब्रह्मसन्ताना वेदवागीश्वरी शिवा। पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुता। षड्यो वेदवती सर्वा हंसी विद्यादिदेवता। विश्वेश्वरी जगद्दात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणी वारुणाराध्या सर्वकर्म प्रवर्तिनी। एकाक्षरपरायुक्त सर्वदारिद्र्यभञ्जिनी। पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत्। एकमूर्ति त्रयीमूर्ति मधुकैटभभञ्जनी। साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी। जाग्रन्ती सर्वसम्पत्ति सुसुप्तान्वेष्टदायिनी। कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना। सर्वावासा सुवासा च बृहत्यष्टिश्च चक्करी। चण्डोगणप्रतिष्ठा च कल्माषी करुणात्मिका। चक्षुष्मती महाघोषा। खड्गचर्मधरासनिः शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी अचिन्त्यलक्षणाकार सूत्रभाष्य निबन्धना सर्ववेदार्थसम्पत्ति सर्वशास्त्रार्थमातृका अकारादीक्षकारान्त सर्ववर्णकृतस्थला सर्वलक्ष्मीः सदानन्दा सारविद्या सदाशिवा सर्वज्ञा सर्वशक्तिश्च केचरी रूपगोचृता अणिमादिगुणोपेता पराकास्ता परागति हंसयुक्त विमानस्था हंसारूढा शशिप्रभा भवानी वासना शक्तिराकृतिस्ताखिलाखिला तन्त्रहेतु विचित्राङ्गी व्योमगङ्गा विनोदिनी वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी महानदी नदी पुण्या गङ्ग्या पुण्यगुणक्रिया समाधिगतलभ्याता श्रोतव्या स्वप्रिया घृणा नामाक्षरपरा देवी उपसर्गनकाञ्चिता निपातोरुद्वयी जङ्गा मातृका मन्त्ररूपिणी आसीना च शयाना च तिष्ठन्ती धावनाधिका लक्ष्यलक्षणयोगाद्या ताद्रूप्यगणनाकृतिः चैकरूपा नैकरूपा चेन्दुरूपा तदाकृतिः समासतधिताकारा विभक्तिवचनात्मिका स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गनन्दिनी गम्भीरा गहना गुह्या योनिलिङ्गार्धधारिणी शेषवासुकी संसेव्या च सालावरवर्णिनी कारुण्याकार सम्पत्तिः कीलकृन्मन्त्रकीलिका शक्ति बीजात्मिका सर्व मन्त्रेष्टाक्षयकामना आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्म सनातनी अविद्या वासना माया प्रकृतिः सर्वमोहिनी शक्तिधारणशक्तिश्च षिडचिच्छक्तियोगिनी वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी विराट् स्वाहा स्वधा शुद्धा निरूपास्तिः सुभक्तिगा निरूपितद्वयी विद्या नित्या नित्यस्वरूपिणी वैराज मार्गसञ्चारा सर्वसत्पथदर्शिनी जालन्धरी मृडानी च भवानी भवभञ्जनी त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी नादातीता स्मृतिः प्रज्ञा दात्री रूपा त्रिपुष्करा पराजिता विधानज्ञा विशेषितगुणात्मिका हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा असङ्ख्येय परार्धान्त स्वरव्यञ्जनवैखरी मधुजिह्वा मधुमती मधुमासोदया मधुः माधवी च महाभागा मेघगम्भीरनिस्वना ब्रह्म विष्णु महेशादि ज्ञातव्यार्थविशेषगा नाभौ वह्निशिखा कारा ललाटे चन्द्रसन्निभा भ्रूमध्ये भास्कराकारा सर्वताराकृतिर्हृदि कृत्तिकादिभरण्यन्त नक्षत्रेष्ट्यार्चितोदया ग्रहविद्यात्मिका ज्योतिर्विन्मति जीविका ब्रह्माण्ड गर्भिणी बाला। सप्तावरणदेवता। वैराजोत्तम साम्राज्या कुमार कुशलोदया। बगला भ्रमराम्बा च शिवदूती शिवात्मिका। मेरुविन्द्याति संस्थाना काश्मीरपुरवासिनी। योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रुता। सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः। सुप्रजाता सुवीरा च सुपोषा सुपतिः शिवा। सुगृहा रक्तबीजान्ता हतकन्दर्पजीविका। समुद्रव्योम मध्यस्था समबिन्दु समाश्रया। सौभाग्यरसजीवा तु सारासार विवेकदृक् त्रिवल्यादि सुपुस्ताङ्गा भारती भरदाश्रिता। नाद ब्रह्ममयी विद्या ज्ञान ब्रह्ममयी परा। ब्रह्मनादि निरुक्तिश्च ब्रह्म कैवल्य साधनम्। कालिकेय महोदार वीर्य विक्रमरूपिणी। वदवाग्नि शिखावक्त्रा महाकवलतर्पणा। महाभूता महादर्पा महासारा महाक्रतुः। पञ्चभूत महाग्रासा पञ्चभूतादिदेवता। सर्वप्रमाणा सम्पत्तिः सर्वरोगप्रतिक्रिया। ब्रह्माण्डान्तर् बहिर्व्याप्ता विष्णुवक्षो विभूषिणी। शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी। हेममाला शिखामाला त्रिशिखा पञ्चमोचना। सर्वागम सदाचारा मर्यादाया तु भञ्जनी। पुण्यश्लोक प्रबन्धाद्या सर्वान्तर्यामि रूपिणी। सामगान समाराध्या श्रोत्रकर्ण रसायनम्। जीवलोकैक जीवातुर्भद्रोदार विलोकना। तडित्कोटिल सत्काण्टिस्तरुणी हरिसुन्दरी। मीननेत्रा च सेन्द्राक्षी विशालाक्षी सुमङ्गला। सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता। देहहृद्दीपिका दीप्ति जिह्म पापप्रणाशिनी। अर्धचन्द्रोल्लसद्दंष्ट्रा यज्ञवाती विलासिनी। महादुर्गा महोत्साहा महादेव बलोदया। दाकिनिद्या साकिनिद्या साकिनिद्या समस्तजुट्। निरङ्कुशा नाकिवन्द्या सदाधारादिदेवता। भुवन ज्ञानि निःश्रेणी भुवनाकारवल्लरी। शाश्वती शाश्वताकारा लोकानुग्रहकारिणी। सारसी मानसी हंसी हंसलोकप्रदायिनी। चिन्मुद्रालङ्कृतकराकोटि सूर्यसमप्रभा। सुखप्राणी शिरोरेखा नददृष्टप्रदायिनी। सर्वसाङ्कर्यदोषग्नि ग्रहोपद्रवनाशिनी। क्षुद्रजन्तुभयग्नी च विषरोगादिभञ्जनी। सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणी। कलिदोषप्रशमनी कोलाहलपुरस्थिता। गौरी कात्सनिकी मुख्या जगन्याकृतिवर्जिता। माया विद्या मूलभूता वासवी विष्णुचेतना। वादिनी वसुरूपा च वसुरत्नपरिच्छदा। छान्दसी चन्द्रहृदया मन्त्रस्वच्छन्दभैरवी। वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका। पीताम्बरमयी चञ्चत् कौस्तुभाहरिकामिनी। नित्या तत्या रमा रमा रमणी मृत्युभञ्जनी। ज्येष्ठा कास्ता धनिष्ठान्ता सराङ्गी निर्गुणप्रिया। मैत्रेया मित्रविन्दा च शेष्यशेषकलासया। वाराणसी वासरताचार्यावर्त जनस्तुता जगदुत्पत्ति संस्थान संहारत्रय कारणम्। त्वमम्ब विष्णु सर्वस्वं नमस्तेऽस्तु महेश्वरी नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये। सिद्धलक्ष्मी महाकाली महालक्ष्मी नमोऽस्तु ते। सद्यो जातादि पञ्चाग्नि रूपा पञ्चक पञ्चकम् तन्त्रलक्ष्मी भवत्यादि राद्याद्येते नमो नमः। सृष्ट्यादिकारणाकार वितते दोषवर्जिते जगलक्ष्मी जगन्माता विष्णुपत्नी नमोऽस्तु ते। नवकोटि महाशक्ति समुपास्य पदाम्बुजे कनत्सौवर्णरत्नाध्ये सर्वाभरणभूषिते अनन्ता नित्यमहिषी प्रपञ्चेश्वरनायकी अत्युच्छ्रितपदान्तस्ते परमव्योमनायकी नाकपृष्ठघटाराध्ये विष्णुलोकविलासिनी वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते रङ्गनायकी भूपुत्री कृष्णे वरदवल्लभे कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते मातुलङ्गमयं केतं सौवर्णचषकं तथा पद्मद्वयं पूर्णकुम्भं कीरं च वरदाभये पाशमङ्कुशकं शङ्खं चक्रं शूलं कृपानिकाम् धनुर्बाणौ चाक्षमालां चिन्मुद्रामपि बिभ्रति अष्टादशभुजे लक्ष्मी महाष्टादशपीतगे भूमिनीलादिसंसेव्ये स्वामि चित्तानुवर्तिनी पद्मे पद्मालये पद्मी पूर्णकुम्भाभिषेचिते इन्दिरे दिन्दिराभाक्षी क्षीरसागरकन्यके भार्गवी त्वं स्वतन्त्रे च वशीकृत जगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतम्। धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रया आन्दोलिकादि सौभाग्यं मत्ते भादि महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्याभोगफलादिकम् आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। पदमेव विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः। अव्याहतमहाभाग्यं त्वमेवाक्षोभ्यविक्रमः समन्वयश्च वेदानाम् अविरोधस्त्वमेव हि। निःश्रेयसपदप्राप्ति साधनं फलमेव च श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी क्लीं कारार्थसावित्री च सौमङ्गल्यादिदेवता श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतं पुनः। सनत्कुमार उवाच। एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिक्षुरैः नमद्भिरार्तैर्दीनैश्च निःस्वत्वैर्भोगवर्जितैः। ज्येष्ठाजुष्टैश्च निःश्रीकैः संसारस्वपरायणैः विष्णुपत्नी ददौ तेषाम् दर्शनम् दृष्टितर्पणम्। सरत्पूर्णेन्दुकोट्याभ धवलापाङ्गवीक्षणैः सर्वान् सत्त्वसमाविस्तान् चक्रे हृष्टा वरं ददौ। महालक्ष्मीरुवाच नाम्नां शास्त्रसहस्रं मे प्रमादाद्वापि यः सकृत् कीर्तयेत् तत्कुले सत्यं वसाम्या चन्द्रतारकम्। किं पुनर्नियमा जप्तुर्मदेक चरणस्य च मातृवत्सानुकम्पाहं पोषकी श्यामहर्निशम्। मन्नामस्तवतां लोके दुर्लभं नास्ति चिन्तितम् मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यत। लुप्तवैष्णवधर्मस्य मद्व्रतेष्ववकीर्णिनः भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां स्तवोऽपि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवर्जितः जपेत् साष्टसहस्रं मे नाम्नां प्रत्यहमादरात्। साक्षादलक्ष्मी पुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूदोऽपि विकलः पतितोऽपि च अवश्यं प्राप्नुयाद् भाग्यं मत्प्रसादेन केवलम्। स्पृहेयम् अचिराद्देवा वरदानाय जापिनः। ददामि सर्वमिस्तार्थम् लक्ष्मीति स्मरतां ध्रुवम्। सनत्कुमार उवाच इत्युक्त्वान्तर्दधे लक्ष्मीः वैष्णवी भगवत्कला इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितम्। स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तडेटट् प्रवदाम्यद्य लक्ष्मीनाम सहस्रकम्। योगिनः पठत क्षिप्रम् चिन्तितार्ता नवाप्स्यत। गार्ग्य उवाच सनत्कुमारो योगीन्द्र इत्युक्त्वा स दयानिधिः अनुगृह्य ययौ क्षिप्रम् तांश्च 12 योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः अस्तम्यां च चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्याममायां च पर्वकाले विशेषतः जपेद्वा नित्यकार्येषु सर्वान् कामान् अवाप्नुयात्। इति श्री स्कन्दपुराणे सनत्कुमार संहितायां श्रीलक्ष्मी सहस्रनाम स्तोत्रम् सम्पूर्णम्।